स्वाहा माधवाय स्वाहा गोविंदाय नमः नमे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः बाबराय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरशनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अमृताय नमः वैष्णवाय नमः दौक्षाय नमः नरसिंहाय नमः अच्युताय नमः धरान्ताय नमः भीमकाय नमः श्रीकृष्णाय नमः पूर्वोक्ते मंत्र विशेषाय शोभाभ्यो देवरतन कर्मणि गालहवत्यादिषु प्रधान होमार्थं अग्निमथनं करिष्ये अक्षतलेलो పెట్టండి अथा अग्निमथनार्थं याज्ञकालाचाग्नेयं गोमयेनानु लिप्य पंचवर्णालंकृत्य तन्मध्ये व्रेहेभिः मण्डलं कृत्वा दर्भानास्तीर्य तत्रारणिं व्रेहेभिः मंडलम व्रेहिभिर्मण्डलं कृत्वा दर्भाणास्तेर्य तत्रारणिं प्रान्मुखं सन्नस्य तद्दक्षिणे मन्थ दण्डोत्तर पट्टिका रज्जूश्च विक्षिप्य रज्जूश्च निक्षिप्य भूमिर्भूम्नेजे मंत्रेण आरण्यां महिमावाहयामि आरण्यां महिमावाहयामि ओम भूमिर्भूम्ना ज्योर्वर्णान्तरिक्षं महित्वा उपस्थेते देवी देवन्नागुन्नाध्यायाधरे इति अरण्यां महिमावाहयामि तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिवे रजक्षरादनो इति मन्त्रेण विष्णुमावाहयामि अग्निदूतं वृणीमहे होतारं विश्ववेदसो अस्य यज्ञसुकृतो इति मन्त्रेण उत्तरपट्टिकायाम् अग्निमावाहयामि ओम नमोऽस्तु सर्पेभ्यो जयके च पृथिवीमनो अंतरिक्षे देभ्यः सर्पेभ्यो नमः इति मन्त्रेण रज्जो वासुकीमावाहयामि ततः पंचोपचार षोडशोपचार पूजां कुर्यात् पंचोपचार पूजां कुर्यात् लभोन्तापने गन्धं वरकल्पयामि आकाशदत्तापने पुष्पं यं वारुस्तत्तापने धूपं पुष्पं तेजस्तत्तापने दीपं वं अमृतत्तापने अमृतोपहारणे वेद्यं संसर्वतत्वात्मने ताम्बूलादि सर्वोपचार पूजार्थमे अक्षतान् समर्पयामि यं वायुतत्वात्मने यं वायुतत्वात्मने धूपं रं तेजस्तत्वात्मने దీపం దీపాన్ని నమస్కారం చేసుకొని ఇక్కడ నుంచి అక్కడ అఖండ దీపానికి ఒకసారి నీటి చేయించవలసి ధూపదీపానాం తే శుద్ధాచమనీయం సమర్పయామి నైవేద్యం కొబ్బరికాయ కొట్టేసి प्रोक्ष्या परिशिच्या नीले चलंడి చుట్టూలు తిప్పండి సత్యంత వర్తేన పరిశించామి అమృతమస్సు అమృతో వస్త్రమసి స్వాహా ఐసలా దించండి ఓం ప్రాణాయ స్వాహా పానాయ స్వాహా వ్యానాయ స్వాహా ఉదానాయ స్వాహా సమానాయ స్వాహా ఐసలా నీలో పెట్టండి मध्ये मध्ये पाणिं समर्पयामि अमृतापितानमसि उत्तराभटं समर्पयामस्तो वृक्षालयं पादवृक्षालयं मुखे शुद्ध आचमनीयं समर्पयामि अक्षतलेंడి ताम्बूलादि सर्वोपचार पूजार्थे अक्षतां समर्पयामि मंगलमहनीराजन दीपं అది వెలిగించండి ఇది వాస్తుహోమం అంట అది గణపతి రేపు కొంచెం నడుస్తుంది ఓం हिरण्यपात्रं मधोः पूर्णं ददाति मदव्योसानीति एकदा ब्रह्मणमुपहरति एकदैव यजमानायुस्तेजो ददाति नीराजनानां ते शुद्धाचमनीयं समर्पयामि
दिव्यरक्षां धारयामि नमस्करोमि हर नमः पार्वतीपदये हर हर महादेव हर वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् अक्षतवे मंत्रपुष्पाञ्जलिं समर्पयामि प्रार्थनापूर्वक नमस्कारान् समर्पयामि कृतपूजया च अक्षतले यज्ञेश्वरार्पणमस्तु Tia, Tia, Tia,